उमाकान्ते रमाकान्ते येषामासीन्मतिः समा नमामि दीक्षितेन्द्रांस्तान्नयषट्कविशारदम् वेदो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरी विपदपाकरणे पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री उमाकान्ते रमाकान्ते येषामासीन्मतिः समा जरेषु निहतैर्निजशक्तिलेशैः येकि भवद्भिरुदिताय अखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्थै माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छविचारो देहा नारायणी नमदभीप्सितकल्पवल्ले सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवाच सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकान्यखिलभूतहिताय यस्य सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यै दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदा तैरम्बिका समभिरक्षतु मां विपद्य सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरधः समाधि त्ववप्यवापतुरभीष्टमनन्यलभ्यम् तामादिदेवतरुणीं प्रणमामि मूर्ना माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदै अष्टादशाहतनवाहतकोटिसङ्ख्यै अम्बा सदा समभिरक्षतु मां विपद्भ्यम् एतच्चरित्रमखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा हतिषीमगपयदीक्षितविरचिता गुड्गोचन्द्रकणास्तपि तेषामपि स्वकगुणैरिन्ददति वपुंषितामीश्वरस्य तरुणीं शरणं प्रपद्य पापाः पुनस्त्यतनय पुनरुत्थुताना दद्यामि हट्पुमय
प्रपद्य इति मन्त्रविदः तपन्ना तपजतट्तिलुखतान्त्रगणन्नयन्ति मखशमादिजननीं जपकान्वजीपा केशकाले सुटुष्केषु दुर्गाचन्द्रदलास्तुतिः सञ्जयो राधसुं हेया सर्वपट्विनिबन्धा वथ श्रीमदभयदीक्षितरिरचिता दुर्गाचन्द्रकलास्तुतिः। उमाकान्ते रमाकान्ते येषामासीन्मतिः समा नमामि दीक्षितेन्द्रां स्तान्नयषट्कविशारदम् वेदो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरी विपदपाकरणे पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री। उमाकान्ते रमाकान्ते येषामासीन्मतिः समा उमाकान्ते रमाकान्ते येषामासीन्मतिः समा प्राह्निज्जरेषु निहतैर्निजशक्तिलेशैः येकि भवद्भिरुदिताय अखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्थै माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छविचारो देहा नारायणी नमदभीप्सितकल्पवल्ले सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकान्यखिलभूतहिताय यस्य सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यै दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदा तैरम्बिका समभिरक्षतु मां विपद्य सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरधः समाधि त्वावप्यवापतुरभीष्टमनन्यलभ्यम् तामादिदेवतरुणीं प्रणमामि मूर्ना माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदै अष्टादशाहतनवा
एतच्चरित्रमखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा हतिशीमगपय्यदीक्षितविरचिता गुड्गोचन्द्रकणास्तपि तेषामपि स्वकगुणैरिन्ददति वपुंषितामीश्वरस्य तरुणीं शरणं प्रपद्य पापाः पुनस्त्यतनय पुनरुत्थुताना दद्यामि रात्रुङ्गपट्य इति मन्त्रविदः तपन्ना तप्पजतट्थिलुखतान्त्रगणन्नयन्ति मखशमादिजननीं जपकाङ्गजीपा केशकाले सुटुष्केषु दुर्गाचन्द्रदलास्तुतिः सञ्जयो राधसु हेया सर्वापद्विनिबन्धा वथ श्रीमदभयदीक्षितरिरचिता दुर्गाचन्द्रकलास्तुति उमाकान्ते रमाकान्ते येषामासीन्मतिः समा नमामि दीक्षितेन्द्रां स्थान्नय षट्कविशारदम् वेदो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरी विपदपाकरणे पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री उमाकान्ते रमाकान्ते येषामासीन्मतिः समा उमाकान्ते रमाकान्ते येषामासीन्मतिः समा प्राह्निज्जरेषु निहतैर्निजशक्तिलेशै येकि भवद्भिरुदिताय अखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्थै माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छविचारो देहा नारायणी नमदभीप्सितकल्पवल्ले सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्त
स्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्य सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यै दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदा तैरम्बिका समभिरक्षतु मां विपद्य सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरधः समाधि त्ववप्यवापतुरभीष्टमनन्यलभ्यम् तामादिदेवतरुणीं प्रणमामि मूर्ना माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदै अष्टादशाहतनवाहतकोटिसङ्ख्यै अम्बा सदा समभिरक्षतु मां विपद्य एतच्चरित्रमखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा हतिशीमगपयदीक्षितविरचिता गुड्गोचन्द्रकणास्तपि तेषामपि स्वकगुणैरिन्ददति वपुंषि तामीश्वरस्य तरुणीं शरणं प्रपद्य पाताः पुनस्त्यतनय पुनरुत्थुताना दद्यामि हट्पुमयमागतैच्छदीतुट् नक्षिरमीये मुखयनं दिव्यालवकुर्लन् तव दिदिरिव तवे शरणं कतुहिस् यथा न जन्मसुकामदात्यमनं कपन्नु स्वच्छपनच्युतपरिव्यवभाषवापु कुपाञ्जम्यः किल युतिर्शनपुण्यमुक्कु समे सदधिगतवटीदवटुकसन्द रात्रिं कपट्य इति मन्त्रविदः तपन्ना तप्पजतट्थिलुखतान्त्रगणन्नयन्ति मखशमादिजननीं जपकाङ्गजीपा केशकाले सुटुष्केषु दुर्गाचन्द्रकलास्तुतिः सञ्जयो राधसु हेया सर्वपट्विनिबन्धा वथ श्रीमदभयदीक्षितरिरचिता दुर्गाचन्द्रकलास्तुतिः उमाकान्ते रमाकान्ते येषमासीन्मतिः समा नमामि दीक्षितेन्द्रां स्थान्नयषट्कविशारदम् वेदो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरी विपदपाकरणे पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री उमाकान्ते
शक्तिलेशै ये कि भवद्भिरुदिताय अखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्थै माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छविचारो देहा नारायणी नमदभीप्सितकल्पवल्ले सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्य सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यै दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदा तैरम्बिका समभिरक्षतु मां विपद्य सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरधः समाधि त्वावप्यवापतुरभीष्टमनन्यलभ्यम् तामादिदेवतरुणीं प्रणमामि मूर्ध्ना माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदै अष्टादशाहतनवाहतकोटिसङ्ख्यै अम्बा सदा समभिरक्षतु मां विपद्भ्यम् एतच्चरित्रमखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा हतिशीमगपयदीक्षितविरचिता गुड्गोचन्द्रकणास्तपि तेषामपि स्वकगुणैरिन्ददति वपुंषितामीश्वरस्य तरुणीं शरणं प्रपद्य पापाः पुनस्यतनय पुनरुत्थुताना दद्यामि हट्पुमयमागतैच्छदीदुट् लक्षिरमीमकयनं दिव्यालवकुर्द तवदिदिरिव तवे शरण कतुहिस् यथा न जन्मसुखानदात्यमनं कपन्नु स्वच्छपनच्युतपरिद्यवभाषवापु कृपाञ्जम्यः किल युतिर्शनपुण्यमुकु समे सदधिगतवृद्धिदवटुकसन्ध्या रात्रिं कपट्य इति मन्त्रविदः तपन्ना उपुजनपुचुवचिमन्यस्वयैर्बलौकु तपजतट्थिलुखतान्त्रगणन्नयन्ति मखशमादिजननीं जपकाङ्गजीपा केशकाले सुटुष्के शुटुर्काचन्द्रदलास्तुतिः सञ्जयो राधसु हेया सर्वपट्विनिबन्धा वथ
उमाकान्ते रमाकान्ते येषामासीन्मतिः समा नमामि दीक्षितेन्द्रां स्तान्नय षट्कविशारदम् वेदो हरीश्वरस्तुत्यां विहर्त्रीं विन्ध्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वोदिता भगवदक्षिपिधानलीला विश्वेश्वरी विपदपाकरणे पुरस्तात् माता ममास्तु मधुकैटभयोर्निहन्त्री उमाकान्ते रमाकान्ते येषामासीन्मतिः समा उमाकान्ते रमाकान्ते येषामासीन्मतिः समा प्राह्निज्जरेषु निहतैर्निजशक्तिलेशै येकि भवद्भिरुदिताय अखिललोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तदायुधस्थै माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलतनया तनुकान्तिसम्पत् कोशोदिता कुवलयच्छ विचारो देहा नारायणी नमदभीप्सितकल्पवल्ले सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवा च सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्य सूक्तान्यशेषनिगमान्तविदः पठन्ति तां विश्वमातरमजस्रमभीष्टवीमि ये वै प्रचित्तपुनरुत्थितशुम्भमुख्यै दुर्भिक्षघोरसमयेन चकारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदा तैरम्बिका समभिरक्षतु मां विपद्य सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरधः समाधि त्वावप्यवापतुरभीष्टमनन्यलभ्यम् तामादिदेवतरुणीं प्रणमामि मूर्ध्ना माहिष्मतीतनुभवं चरुरुं च हन्तुम् आविष्कृतैर्निजरसादवतारभेदै अष्टादशाहतनवाहतकोटिसङ्ख्यै अम्बा सदा समभिरक्षतु मां विपद्य एतच्चरित्रमखिलं लिखितं हि यस्य सम्पूजितं सदन एव निवेशितं वा हतिशीमगपय्यदीक्षितविरचिता गुड्गोचन्द्रकणास्तपि तेषामपि स्वकगुणैरिन्ददति वपुंषितामीश्वरस्य तरुणीं शरणं प्रपद्य पापाः पुनस्त्यतनय पुनरुत्थुताना दद्यामि हट्पुमय
भृङ्गपट्य इति मन्त्रविदः तपन्ना तपजतट्थिलुखतान्त्रगणन्नयन्ति मखशमादिजननीं जपकाङ्गजीपा केशकाले सुटुष्केषु दुर्गाचन्द्रदलास्तुतिः सञ्जयो राधसुं हेया सर्वापद्विनिबन्धा वथ श्रीमदभयदीक्षितरिरचिता दुर्गाचन्द्रकलास्तुतिः